नमस्ते प्रिय प्रेक्षकाः। अत्र योगविषयः एव अस्माभिः चर्च्यते। अद्य त्रिग्रहयोगे आगताः ग्रहाः सूर्यः, चन्द्रः, गुरुश्च भवति। अस्य योगफलं कीदृशमिति भवन्तः विजानन्तु। आदावेव अहं श्लोकं पठामि। क्रुद्धो माया निपुणः सेवाकुशलो विदेशगमनदः मेधावी चबलमदिः सहस्थितेरर्कशशिजीवैः। अत्र सहस्थितैः सह तिष्ठन्ति इति सहस्थाः, तैः सहस्थैः। अत्र त्रिग्रहयोगे सह स्थैः कीदृशैः? रवि शशि जीवैः। त्रिग्रहयोगः के भवन्ति? आदित्यः भवति, चन्द्रः भवति, जीवस्य गुरुश्च भवति। तेषां योगे त्रिग्रहयोगे कीदृशः नरः अस्ति? स्वयं जनः सः क्रुद्धः भवति, सः कोपिष्ठः भवति। क्रुद्धः इत्यस्य कोपे तिष्ठति इति क्रुद्धः इत्येव विग्रहः। सः अत्यन्तं कोपशीलः भवति, कोपे तिष्ठति सदा। पुनः सः भवति मायापटुः भवति। अत्र मायापटुः इत्यस्य सः कपटक्रियासु निपुणः भवति, सः परेषां वञ्चयिता भवति इत्यर्थः। सः सेवाकुशलः भवति, सेवायां कुशलः भवति। अन्यान् सेवितुं सस्य मतिः अस्ति, सः अन्यकार्यनिरतः भवति इत्यर्थः। पुनः सः विदेशगमनतः भवति। अत्र कुशलः इत्यपि वाच्यमस्ति। सः विदेशगमने, विदेशसञ्चारे, स्वदेशं परित्यज्य अन्यदेशे स्वस्य कर्मणि व्यापृतः तत्परः कुशलः भवति इत्यर्थः। ततः परं सः मेधावी भवति। मेधा अस्याः अस्ति इति मेधावी। सः बुद्धिशाली भवति इत्यर्थः। सः चपलमतिः भवति। चपलामतिः यस्य सः चपलमतिः, सः अत्यन्तं चञ्चलमनस्कः भवति। अस्य मनसः स्थैर्यं नास्ति, स्थिरता नास्ति। सः अत्यन्तं चञ्चलयुक्तः सन् स्वकर्मसु अस्य पूर्तीकरणस्य विषये च चञ्चलमतित्वं बहु क्लेशं संजनयति इत्यर्थः। अत्र योगकर्तारः, त्रिग्रहयोगकर्तारः आदित्यः, चन्द्रः, जीवश्च भवति। धन्यवादः।